तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः शीक्षां यास्यामः वर्णस्वरः मात्रापदं सामसन्धानः इत्युक्तशीक्षाध्यायः सकलौ यशः सकलौ ब्रह्मवर्चसम् अदालस्सहुं हिदाया उपनिषदं यास्यामः पंचस्वधिकरणेषु अधिलोकमधिज्योतिषमधिविद्यमधिप्रजमध्यात्मा तावासहुंहिता इत्यासक्षरे तदादिलोकम् पृथिवीभूमरूपम् यौरुत्तररूपम् आकाशसन्धिः वायुस्सन्धानम् विद्यविज्योतिष अतादिविद्यम् अग्निपूर्वरूपम् आदित्य उत्तर रूपम् आपसन्धिः वैद्युतसन्धानम् इत्यादि ज्योतिषम् अदादि विद्यम् आचार्य पूर्वरूपम् अन्देवादित्तर रूपम् विद्यासन्धिः प्रवचनगुं सन्धानम् इत्यादि विद्यम् अदादि प्रजम् माघापूर्वरूपम् शिवोत्तर रूपम् प्रजासन्धिः प्रजननगुं सन्धानम् इत्यादि प्रजम् अदाध्यात्मम् अवराहनपूर्वरूपम् उत्तराहनरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मम् इति भामहासहुंहिताः य एवमेधामहासहुंहिता व्याख्याता वेद सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेन अन्नाद्येन सुवर्ग्येन लोकेन यस्कन्दशां वृषभो विश्वरूपः सद्भोग्यो समुदात् सम्बभूव तमेन्द्रो मेधया कृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विसर्जनम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मण कोशोऽधि भेदया विहितः सुतं मे गोपाय आवहन्ति वितन्वाना दुर्वाणासीरमात्मनः वासगुंसिममगावस्य अन्नभावे सर्वदा ततो मे श्रियमावह योमसां वसुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यशोचने सानि स्वाहा श्रेयान्वश्च सोसानि स्वाहा संभावः प्रविदानि स्वाहा समावः प्रविश स्वाहा तस्मिन् जगत्ससागे निवगाकं द्वयमृगे स्वाहा यदा भप्रवतायन्ति यदा मासा अगर्जनम् एवं मां ब्रह्मचारिणः तादरायन्तु सर्वतः स्वाहा पृथिवीतोऽसि प्रमापादि प्रमापद्यत्वा भूर्भुवस्सु परिदिवायेनास्ति श्रोम्यातयः नादामुखमैतां चतुर्थीम् आकाशमध्यप्रमेतयते मकैरे तद्ब्रह्म स आत्मा अङ्गान्यज्ञादेवाः भूरिवा अयं लोकः भुवैद्यन्तरिक्षं सुवरिद्यवसभोगः मगैद्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते पूरिवाग्निः भुवैदि वायुः सुवरिद्यादित्यः मगैश्चन्द्रमाः चन्द्रमसः वाव सर्वाणि ज्योतिकुंसि महीयन्ते पूरिदिवासः भुवैदि सामानि सुवरिति योगुंसि मगैदि ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते पूरिति वैप्राणः भुवैद्यभानः सुवरिति व्यानः मगैद्यन्नाम् अन्नेन वाव सर्वे प्राणा महीयन्ते तावानेकाश्चतस्रचतुस्रा चतस्रचतस्रो व्याहृतयः आयो
इति वायौ सुवरिद्या विद्ये मख इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिः वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मा प्राणारामं मन आनन्दं शान्ति समृद्धमम् इति प्राचीनयोग्योगास्व पृथिव्यन्तरिक्षं द्यौर्योगाङ्गरदिशाः अग्निर्वायुरादिक्षन्द्रमा नक्षत्राणि आपवोषधयो वनस्पतयः आकाश आत्मा इत्यभिभूतम् अथाध्यात्मं प्राणो ज्ञानो वान उदानः समानः चक्षुश्रोत्रं मनो वाक् त्वत्सर्वमापुंसकृष्णावाप्तिमध्या एतदभिप्राय शिरो आन्तं वायुगं सर्वम् आत्मेनैव वाक्तद्वस्पृणोति ओमिति ब्रह्म ओमिदं सर्वम् ओमित्येतदनुगुणभयसमवाप्यो श्रावयेद्याश्रावयन्ति ओमिति सामानि गायन्ति ओमिति सत्प्राणि समुंसन्ति ओमित्यग्वर्यमभिरमनुगृहाति ओमिति ब्रह्म प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाह ब्रह्मोपा प्रवाणीति ब्रह्मैवोपाप्नोति स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपस्य स्वाध्याय प्रवचने च तपस्य स्वाध्याय प्रवचने च तपस्य स्वाध्याय प्रवचने च अग्नेयस्य स्वाध्याय प्रवचने च अग्निहोत्रस्य स्वाध्याय प्रवचने च अतिशयस्य स्वाध्याय प्रवचने च मानुषस्य स्वाध्याय प्रवचने च प्रजास्य स्वाध्याय प्रवचने च प्रजास्य स्वाध्याय प्रवचने च प्रजाविश्य स्वाध्याय प्रवचने च सत्यमिति सत्यवताराधीरः अवैति तपो नित्यपौरुषिः स्वाध्याय प्रवचने ये वेदिनालो मौद्गल्यः तद्दिगमः अहं वृक्षस्य हेरिव कीर्तिवृष्टं गिरेरिव ऊर्ध्वपवित्रो वादिनीव सुमनमस्मि द्रविणपुंसवत्सं स्वेदामृतोक्षितः इति सनमो वेदानवचनं वेदमनुच्चारयामं देवासिनमनुशास्ति सत्यं वद धर्मं चर स्वाध्यायान्मा प्रमदः आचार्याय प्रियन्तरमागस्य प्रदानन्दं माव्यहतेत्ति सत्यान्न प्रमदितव्यं धर्मान्न प्रमदितव्यं कुशलान्न प्रमदितव्यं भूत्यैन प्रमदितव्यं स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यं देवकृताभ्याभ्यान्न प्रमदितव्यं मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव ज्ञान्यावत्यानि कर्माणि तानि सेवितव्यानि नोहितराणि ज्ञानस्नागतं सुतैतानि तानि त्रयोवास्यानि नोहितराणि ये एतास्मस्यया पुंसो ब्राह्मणाः येषां त्वयासेन प्रस्पतिधव्यं श्रद्धया देयम् अश्रद्धया देयं श्रिया देयं क्रिया देयं क्रिया देयं संविदा देयं अदयदिते कर्मविचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः संहर्षिणः युक्ताः अलुक्षा धर्मकामास्युः यदा ते तत्र वर्तेरन् तदा तत्र वर्तेताः अदाव्याख्यादेषु एतत्र ब्राह्मणाः संहर्षिणः युक्ताः अलुक्षा धर्मकामास्युः यदा तेषु वर्तेरन् तदा तेषु वर्तेताः एष आदेशः एष उपदेशः एषा वेदोपनिषत् एतदनुशासनं येकमुपासितव्यं येकं वैतदुपास्यं तन्नो वित्रच्छं वर्णः तन्नो भवत्पर्यमा तन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीत् तद्वक्तारमावीत् आवेन्नाम् आवीत् वक्ता
शांति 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 अग्निः अग्नेरापः पृथिव्या ओषधयः ओषधीभ्योऽन्नो अन्नात् पुरुषः स वा एष पुरुषोन्नरसमयः सस्येममेव शिरः अयं दक्षिणपक्षः अयमुत्तरपक्षः अयमात्मा इदमुच्छं प्रतिष्ठा तथाप्येष श्लोको भवति